ह्यः मया अन्ते उक्तमस्ति श्वः निर्विकल्पकं सविकल्पकम् इति विषये उच्यते इति। अत्र मानमेयोदय ग्रन्थे प्रत्यक्ष विषये सन्निकर्षाः उक्ताः। भवन्तः जानन्त्येव तर्कसंग्रहे इन्द्रियार्थ सन्निकर्षः षड्विधः इति उक्तमस्ति। भाट्टमते समवायः संबंधः न स्वीक्रियते। समवायः इति संबंधः वैशेषिकैः कल्पितः, प्राभाकरैः अंगीक्रियते, परन्तु भाट्टाः समवायस्थाने तादात्म्यम् इति संबंधम् अंगीकुर्वन्ति। तदनुसारेण इन्द्रियार्थ सन्निकर्षं ते निरूपयन्ति। अयं विषयः तथा प्रधानभूतः न इति कृत्वा अस्माभिः तत्र विचारः न क्रियते। तच्च इन्द्रियसन्निकर्षजं ज्ञानं द्विविधं निर्विकल्पकं सविकल्पकं चेति इति एकः ग्रन्थः वर्तते। तदारभ्य अस्मिन् दिने अस्माभिः निर्विकल्पक सविकल्पक रूप प्रत्यक्षद्वयं किंचित् निरूप्यते। प्रत्यक्षं निर्विकल्पकं सविकल्पकम् इति द्विविधं वर्तते। निर्विकल्पक विषये बहवः पक्षाः सन्ति। नैयायिकमते एव पक्षभेदः वर्तते। वयम् अत्र अस्मिन् दिने भाट्टमतं, बौद्धमतं, शाब्दिकमतं, तार्किकमतञ्च निर्विकल्पक विषये पश्यामः। निर्विकल्पकं किमिति ज्ञायते चेत् सविकल्पकस्य ज्ञाने क्लेशः न भवति। निर्विकल्पकं नाम किम् इति चेत् इंद्रिय सन्निकर्ष अनन्तरमेव द्रव्यादि स्वरूप मात्रावगाही शब्दानुगम शून्यं यत् सम्मुग्ध ज्ञानं जायते तत् निर्विकल्पकम्। निर्विकल्पकम् इत्यस्ति किल, तत् शब्देनैव ज्ञायते। विकल्प शब्देन विशिष्टः कल्पः उच्यते। कल्पो नाम प्रकारः। विशेषेण कश्चन प्रकारः यस्मिन् ज्ञाने नास्ति तत् ज्ञानं निर्विकल्पकम्। इंद्रिय सन्निकर्ष समनन्तरमेव द्रव्यादि स्वरूप मात्रस्य ज्ञानं भवति। तत् ज्ञानं सम्मुग्ध आकारम् इति उच्यते। तत्र शब्दानुगमः न भवति। शब्दानुगमो नाम यदि एकं वस्तु वयं पश्यामः तस्मिन् समये अस्य अर्थस्य अयं शब्दः इत्यपि विषयीक्रियते ज्ञानेन, तत् ज्ञानं शब्दानुगमयुक्तम्। एकं घटं पश्यामः, घट प्रत्यक्ष काले घटस्य वाचकः यः शब्दः तच्छब्दोपि तस्मिन् प्रत्यक्षे यदि भासते तत् प्रत्यक्षं शब्दानुगम युक्तम्।
तद्वस्तु शब्दानुविद्धं भासते इति स्वीक्रियते। तादृश ज्ञानं सविकल्पकम्। शब्द अनुवेद शून्यं। शब्द अनुवेद शून्यं नाम शब्दस्य तत्र भानं नास्ति इत्यर्थः। एवञ्च द्रव्यादि स्वरूपमात्रं भासते, तत्र विशेषाकारः न भासते, शब्दोपि न भासते। तादृशं ज्ञानं किं भवति? तादृशं ज्ञानं निर्विकल्पकं भवति। तत्र उक्तमस्ति आचार्यैः भट्टपादैः, अस्ति ह्यालोचन ज्ञानं प्रथमं निर्विकल्पकं, निर्विकल्पकस्य आलोचनम् इति नाम। बालमूकादि विज्ञान सदृशं शुद्ध वस्तुजं। बालमूकादि विज्ञान सदृशं, बालस्य मूकस्य च यत् ज्ञानं भवति तादृशं ज्ञानम् इति उच्यते। बालस्य मूकस्य च विज्ञानं निर्विकल्पकमिति अनेन उच्यते। तत् ज्ञानं यथा वा सम्मुग्धाकारं भवति। प्रकार विशेष विशिष्टतया वस्तु अवगाही न भवति तद्वती इत्यर्थः। शुद्ध वस्तुजं, शुद्धेन वस्तुना जायते, विशिष्ट वस्तुना न जायते इत्यर्थः। कथमिति स्पष्टी भवति। न विशेषः न सामान्यं तदानीम् अनुभूयते। तयोराधारभूता तु व्यक्तिरेवावसीयते। विशेष प्रकारः सामान्य प्रकारः तत्र न अवभासते, केवलं व्यक्तिमात्रम् अवभासते इति भाट्टानां मतम्। अत्र शास्त्रदीपिकायां पार्थसारथिमिश्रैरपि एवमेव उक्तमस्ति। परन्तु केचन एवं वदन्ति, इदं मतं नैयायिकानां निर्विकल्पक सिद्धान्तात् न अतिरिक्तं भवति इति वदन्ति। नैयायिकाः वदन्ति निर्विकल्पके प्रकारः नाम विशेषणं, विशेषणं भासते, विशेष्यं भासते, संबंधो भी भासते, परंतु विशिष्टं न भासते इति वदन्ति। इदमेव भट्टपादानाम् अभिमतम् इति केचन वदन्ति। परन्तु एतत् श्लोकद्वयं कुमारिलभट्टानां यदि पश्यामः तदानीम् एवं ज्ञायते, केवलं व्यक्तिमात्रं निर्विकल्पके भासते इति अवगच्छामः। अथवा तयोराधारभूता तु व्यक्तिरेवावभासते इति या पंक्तिः वर्तते तस्याः पंक्तेः अयम् अर्थः। कः अर्थः इति चेत् विशेषणं भासते, विशेष्यं भासते, विशेषण विशेष्य भावः परं न ज्ञायते। इदमेव मतं नैयायिकानां, तदेव मतं एतेषाम् इष्टम् इत्यपि वक्तुं शक्यते। स्पष्टतया अहं वदामि,
पश्यन्तु अयं गौः इति ज्ञानं सविकल्पकम्। तत्र अयम् इति विशेष्यं भासते। गौः इति गोत्वं विशेषणं भासते। निर्विकल्पकेपि गोत्वं भासते, विशेष्यं भासते, तयोः सम्बन्धः समवायः भासते। परन्तु निर्विकल्पकस्य सविकल्पकस्य च को भेदः इति चेत् सविकल्पकं गोत्व प्रकारकं गो विशेष्यकं भवति। निर्विकल्पके तावत् इदं भासते गोत्वं गौः संबंधश्च, परन्तु निर्विकल्पकं ज्ञानं गोत्व प्रकारकं न भवति। गोत्वं विषयः तावदेव। गोत्वं विषयः, गौः विषयः, संबंधो विषयः, न तु निर्विकल्पके गोत्वं प्रकारः। संबंधः संसर्गः, गौः विशेष्य इति भेदः। अतएव निष्प्रकारकं ज्ञानं निर्विकल्पकम् इति लिखन्ति ग्रंथकाराः। निष्प्रकारकं नाम निर्विकल्पके ज्ञाने प्रकारता न भवति इत्यर्थः। प्रकारता निरूपकं निर्विकल्पकं न भवति, विशेष्यता निरूपकं निर्विकल्पकं न भवति इति अर्थः अत्र लब्धः वर्तते। अत्र ग्रंथकारः वदति यत्तु तदनन्तरं शब्दस्मरण सहकृतं जात्यादि विशिष्ट वस्तु विषयं रक्तोऽयं घटोऽयम् इत्यादि व्यक्त विज्ञानं तत् सविकल्पकम् इति। पश्यन्तु, शब्दस्य स्मरणं भवति, जात्यादि विशिष्ट वस्तु विषयकं ज्ञानं भवति। अयं रक्तः, अयं घटः, अयं चलति, अयं देवदत्तः इत्यादि ज्ञानं यत् भवति तत् ज्ञानं सविकल्पकं भवति। सविकल्पक ज्ञाने किंचित् प्रकारकत्वं भवति, किंचित् विशेष्यकत्वं भवति। केचन एवं व्याख्यानं कुर्वन्ति, तेषां कश्चन भ्रमः वर्तते। निर्विकल्पके गोत्वं प्रकारतया न भासते, सविकल्पके गोत्वं प्रकारतया भासते इति केचन विवरणं कुर्वन्ति। इदम् अयुक्तम्। न हि सविकल्पके सविकल्पकेऽपि गोत्वं प्रकारतया भासते। गोत्वं प्रकारः इति सविकल्पकं न विषयीकरोति। सविकल्पके यत् भासते गोत्वं तत् तत्र प्रकारता अस्ति। प्रकारतया गोत्वं भासते इति न वक्तव्यम्। इदं सूक्ष्मं वर्तते। गोत्वे प्रकारता अस्ति, सविकल्पके प्रकारता अस्ति इति। तत्र किं भवति, शब्दस्मरण सहकृतं तत् तस्य विवरणं मया पूर्वमेव कृतमस्ति। अयं घटः इति ज्ञानं यदा भवति, घटवाचक शब्दस्य स्मरणं तदानीं भवति वा न वा? भवति इति। तत्र सविकल्पकं पञ्चविधं भवति। नामकल्पना,
चैत्रः अयम्, जाति कल्पना अयं गौः, गुणकल्पना नीलोऽयम्, क्रियाकल्पना चलति अयम्, एवं द्रव्यकल्पना दण्डी अयम्, एवं तत्र पंचधा सविकल्पकं विभक्तम्। एतादृश कल्पना नास्ति चेत् निर्विकल्पम् इति। तत्र शाब्दिकाः निर्विकल्पकं नास्ति इत्याहुः। शाब्दिकमते निर्विकल्पकमेव नास्ति। शाब्दिकमते निर्विकल्पकं नास्ति, अद्वैत वेदान्तिनां मते निर्विकल्पकं नास्ति। यद्यपि अपरोक्षाकारा वृत्तिः तैः स्वीक्रियते तत् निर्विकल्पकं, परन्तु व्यवहारदशायां निर्विकल्पकं नास्ति। माध्व वेदान्ते निर्विकल्पकं नास्ति। विशिष्टाद्वैतीनां सिद्धान्ते निर्विकल्पकं नाम्ना अस्ति, निष्प्रकारकं ज्ञानं नास्त्येव। एवं शाब्दिकानां मते निर्विकल्पकं नास्त्येव। तदेव उक्तमस्ति, न सोऽस्ति प्रत्ययो लोके यशब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। भर्तृहरेः इदं पद्यं। तत्र कोऽपि प्रत्ययः शब्द अनुगमं विना न भवति। एवञ्च निर्विकल्पकं समुग्धाकारं वस्तुमात्र अवभासम् इति भवता यद् उक्तमस्ति तत् अयुक्तम्। तादृशं ज्ञानमेव नास्ति इति तेषाम् आशयः। अत्र समाधानम् उच्यते। शब्दस्मरणम् अपेक्षितं चेत् पूर्वम् अर्थदर्शनम् अपेक्षितम्। पूर्वम् अर्थदर्शनाभावे शब्दस्मरणं कथं भवति? पश्यतु, वयं भाट्टाः एवं वदामः। प्रथमतः सम्मुग्धाकारं ज्ञानं, वस्तुनः सम्मुग्धाकारं ज्ञानं भवति। अनन्तरम् अस्य अर्थस्य यः शब्दः सः शब्दः स्मर्तुं शक्यते, तत्स्मरण सहकृतं सविकल्पकं जायते इति वदामः। प्रथमतः अर्थ ज्ञानमेव दर्शनमेव नास्ति चेत् कथं शब्द विशिष्टतया अर्थज्ञानं भवति? पूर्वम् अर्थदर्शनं भवति चेत् शब्दस्य स्मरणं भवितुमर्हति। प्रथमतः अर्थदर्शनं नास्ति, प्रथमज्ञाने एव शब्दस्मरण विशिष्टतया अर्थः स्मर्यते। प्रथमतः एव शब्दस्मरण विशिष्टतया अर्थज्ञानं भवति इति कथनं कथं संगच्छते इति ते पृच्छन्ति भाट्टाः। सौगतास्तु इति। सौगताः नाम बौद्धः सर्वज्ञः, सुगतो बुद्धः, धर्मराजस्तथागतः इति निघण्टुः। सौगतः नाम बौद्धः। बौद्धः वदति निर्विकल्पकमेव प्रत्यक्षं। धर्मकीर्तिः न्यायबिन्दौ उक्तवान्, प्रत्यक्षं कल्पनापोढम् अभ्रान्तम् इति। तत्र प्रत्यक्षं नाम किम् इति पृष्टे वदति धर्मकीर्तिः,
कल्पनापोढं कल्पना यत्र नास्ति कल्पनापोढं अभ्रान्तम् इति अभ्रान्तं नाम भ्रान्ति भिन्नं भ्रान्तिः प्रत्यक्षं न भवति इति परन्तु दिङ्नागः प्रत्यक्षं कल्पनापोढम् इत्येव वदति सः अभ्रान्तम् इति पदं न योजयति कुतः इति चेत् निर्विकल्पकम् एव प्रमा तेषां मते सविकल्पकं भ्रमः एव सविकल्पक वारणार्थं किल अभ्रान्तम् इति वक्तव्यं तत्र निर्विकल्पक भिन्नं सर्वमपि भ्रमः इति येषां मते स्वीक्रियते तेषां मते अभ्रान्तम् इति पदं किमर्थम् अभ्रान्तम् इति पदं तेषां मते अनावश्यकं भवति इति तेषाम् आशयः तत्र सौगताः वदन्ति निर्विकल्पकमेव प्रत्यक्षं भवति सविकल्पकं प्रमैव न भवति सविकल्पकं प्रत्यक्षमेव न भवति इति तेषाम् आशयः तदपि अयुक्तम् तस्य प्रत्यक्षतया लोकसिद्धस्य निषेधे लोकविरोधः सविकल्पकं प्रत्यक्षम् इति लोके प्रसिद्धमस्ति सविकल्पकं प्रत्यक्षम् इति लोके प्रसिद्धमस्ति तस्य निराकरणं यदि क्रियते तर्हि लोकविरोधः भवति शास्त्रं सर्वमपि लोकानुसारी भवति भवन्तः इदम् अवगच्छन्तु अस्माकं दर्शनानि सर्वाण्यपि लोकानुरोधेन भवन्ति विशिष्य मीमांसा शास्त्रं सहस्रन्यायात्मकम् इति उच्यते एकैक अधिकरणेपि न्यायशिक्षणं भवति न्यायाः उच्यन्ते ते च न्यायाः लोके सञ्चार्यन्ते इति सर्वे चिन्तयन्ति तथा नास्ति आचार्याः कुमारिलभट्टाः वदन्ति तथा नास्ति लोके ये न्यायाः सन्ति तेषां न्यायानां परिष्कारः मीमांसा शास्त्रे क्रियते लोकानुसारेण मीमांसा शास्त्रं लोकानुसारेण न्यायशास्त्रं लोकानुसारेण शास्त्राणि वर्तन्ते एवञ्च लोकविरोधेन सविकल्पकमेव नास्ति इति कथनम् अयुक्तम् इति वदति अत्र एकः श्लोकः चन्द्रशब्दाभिधेयत्वं शशिनः यो निषेधति स एव सविकल्पस्य प्रत्यक्षत्वं निवारयेत् शशिनः चंद्र शब्द वाच्यत्वं नास्ति इति यः वदति सः सविकल्पकं प्रत्यक्षं न इति वक्तुं शक्नोति सविकल्पकं प्रत्यक्षम् इति कः वदेत् चंद्र शब्दस्य शशि अर्थः न इति यः वदति सः वदति इत्युक्तमस्ति अपि च भवतां मते अर्थक्रियाकारित्वं प्रमात्वं यत् ज्ञानम् अर्थक्रियां जनयति अर्थक्रिया नाम प्रवृत्तिः सफल प्रवृत्तिः यत् ज्ञानम् अर्थक्रियाजनकं तत् प्रत्यक्षम् इति स्वीक्रियते सविकल्पकेनापि क्षन्तव्यं तत् ज्ञानं प्रमा इति स्वीक्रियते सविकल्पकेनापि अर्थक्रिया भवति तर्हि सविकल्पकं प्रमा कुतः न भवति सविकल्पकं प्रमा कुतः न भवति सविकल्पकस्य प्रमात्वं वक्तव्यमेव निर्विकल्पकमेव प्रमा निर्विकल्पक भिन्नं सर्वं
अप्रमा इति कथनम् अयुक्तम्। तत्र बौद्धः वदति काञ्चन समीचीनां युक्तिं वदति, परन्तु सा युक्तिः एतैः न स्वीक्रियते, परन्तु युक्तिः अस्माभिः द्रष्टव्या। सविकल्पकं प्रमा इति भवता कथम् उच्यते? सविकल्पकेनापि अर्थक्रिया भवति, लोके दृश्यते किल इति चेत् तथा नास्ति। अर्थक्रियाकारित्वं सविकल्पकस्य नास्त्येव, निर्विकल्पकस्यैव भवति। कदाचित् सविकल्पकेन अर्थक्रिया भवति, दैवात् भवति। अर्थतः अति विप्रकर्षाभावात् इत्युक्तम्। निर्विकल्पकं प्रथमतः भवति, अनन्तरं सविकल्पकं भवति। निर्विकल्पके वस्तुमात्रं विषयः, सविकल्पके धर्म विशिष्टः पदार्थः विषयः, परन्तु उभयत्रापि वस्तु विषयः वर्तते। उभयत्रापि सविकल्पके निर्विकल्पके च वस्तु विषयः वर्तते। एवञ्च निर्विकल्पकम् अर्थक्रियाकारी भवति, तदेव प्रमा। सविकल्पकमपि तत्र अर्थं विषयीकरोति किल, केवलम् अर्थं न विषयीकरोति, किंचित् विशिष्टतया अर्थं विषयीकरोति। परन्तु सविकल्पकमपि अर्थं विषयीकरोति, सविकल्पकमपि अर्थं विषयीकरोति इत्यतः अति विप्रकर्षः नास्ति। विप्रकर्षो नाम दूरत्वम्, अति दूरत्वं नास्ति। एवञ्च दैवात् अर्थक्रियाकारित्वं भवति, स्वाभाविकम् अर्थक्रियाकारित्वं नास्ति। तत्र मणिप्रदीपप्रभयोः इति पङ्क्तिरस्ति। मणिप्रभयोः इति विषयः ग्रन्थान्तरेषु विस्तृतः वर्तते। अयम् अन्यः विषयः। पश्यतु, मणिप्रभा वर्तते, मणिप्रभायां मणिबुद्धिः भवति। अयं मणिः इति बुद्धिः भवति। अनया बुद्ध्या हस्तं प्रसारयति, मणिं गृह्णाति। अन्यत्र प्रदीपप्रभा वर्तते, प्रदीपप्रभायां मणिबुद्धिः भवति, हस्तं प्रसारयति, मणिः न लभ्यते। मिथ्याज्ञान अविशेषेपि इदं ज्ञानद्वयमपि मिथ्या, इदं ज्ञानद्वयमपि मिथ्या। अर्थक्रियायां विशेषः वर्तते किल। एकं मिथ्याज्ञानं मणिं प्रापयति, अपरं प्रदीपप्रभायां मणिबुद्धिः, अपरं प्रदीपप्रभायां मणिबुद्ध्यात्मकं यत् ज्ञानं, तत् ज्ञानं मणिं न प्रापयति। तदेव उच्यते विशेषः अर्थक्रियां प्रति इति। मणिप्रदीपप्रभयोः मणिबुद्ध्याभिधावतोः मिथ्याज्ञानाविशेषेपि विशेषः अर्थक्रियां प्रति अभिधावतोः इति न आभिमुख्येन धावतोः पुरुषयोः इति अर्थः। प्रकृते पश्यतु, सविकल्पकं भ्रमः, अन्यानि भ्रान्तानि ज्ञानानि सन्ति। सविकल्पकम् अर्थक्रियाकारी भवति, अन्यानि भ्रमात्मक ज्ञानानि, अन्यानि भ्रमात्मक ज्ञानानि
अर्थक्रियाकारीणि न भवन्ति। भ्रान्तत्व अविशेषेपि एकं ज्ञानम् अर्थक्रियाकारी भवति, अपरं ज्ञानम् अर्थक्रियाकारी कुतः न भवति इति चेत् तत्र दृष्टान्तः प्रमाणवार्तिके अयं श्लोकः। एतावदुक्त्वा सौगतः अन्यां युक्तिं वदति, विकल्पः मिथ्या अवस्तुभूत सामान्यादि विषयत्वात् इति। विकल्पो नाम सविकल्पकं, सविकल्पकं मिथ्या भ्रमः। कुतः? अवस्तुभूत सामान्यादि विषयत्वात्। तत्र बौद्धानां मते स्वलक्षणम् इति कश्चन पारिभाषिक शब्दः वर्तते। स्वलक्षणं, स्वलक्षणं नाम स्वेन व्यावर्त्यमानम् इत्यर्थः। लक्षणम् इति शब्दस्य लक्ष्यते अनेन इति व्युत्पत्तिः। स्वयं व्यावर्तकम् इत्यर्थः। नाम घटः वर्तते, पटात् व्यावर्तते, पटात् भिन्नतया ज्ञायते घटः। केन केन धर्मेण? घटत्वेन धर्मेण। घटत्वम् अस्ति इत्यतः घटः पटादिभ्यो व्यावर्तते। परन्तु बौद्धः घटत्वम् इति सामान्यं न स्वीकरोति। सामान्यं नाम समानो धर्मः। सर्वेषु घटेषु अनुवृत्तः कश्चन धर्मः घटत्वं, पटत्वम्। एतादृश धर्मं ते न स्वीकुर्वन्ति। के न स्वीकुर्वन्ति? बौद्धाः न स्वीकुर्वन्ति। बौद्धाः न स्वीकुर्वन्ति। स्वरूपापेक्षया अतिरिक्तं धर्मं न स्वीकुर्वन्ति। अपोहवादः इत्युच्यते। तत् सर्वं तु ग्रन्थान्तरात् अवगन्तव्यम्। इदानीं तत्र अस्माकं विस्तरः भविष्यति, अहं तद् न वदामि इदानीं। तत्र सामान्यं वा गुणो वा धर्मी अपेक्षया अतिरिक्तः गुणः तैः न स्वीक्रियते। धर्मी अपेक्षया अतिरिक्ता क्रिया न स्वीक्रियते। एवञ्च किं वक्तव्यं? धर्मधर्मी भावः तैः न स्वीक्रियते। इतोपि स्पष्टतया वक्तव्यं चेत् धर्मापेक्षया अतिरिक्तः धर्मी तैः न स्वीक्रियते इत्यपि वक्तुं शक्यते। पश्यामः, सविकल्पकम् अयं गौः इति वर्तते। तत्र गोत्व विशिष्ट व्यक्ति विषयकं भवति सविकल्पकम्। गोत्वमेव अप्रसिद्धम् अस्ति। गोत्वमिति किञ्चित् वस्तु नास्त्येव। अवस्तु विषयकं ज्ञानं कथं प्रमा भवेत्? शशशृङ्ग विषयकं ज्ञानं प्रमा भवति वा? न भवति इति तेषां मतं। तत्र ग्रन्थकारः खण्डनं करोति। यदि सविकल्पकम् अप्रमाणम्, अनुमानम् अप्रमाणं स्यात्। अनुमानं विकल्परूपमेव भवति। अनुमानं विकल्परूपमेव भवति। विकल्पत्वात् नाम सप्रकारकत्वात्, किंचित् विशिष्ट विषयकत्वात्। यदि सविकल्पकम् अप्रमाणं, तदा अनुमानम् अप्रमाणं भवतु, अनुमानम् अप्रमा भवतु। तत्र प्रश्नः कर्तुं शक्यते, भो अनुमानम् अप्रमा कथं भवितुमर्हति? अनुमानं तैः स्वीक्रियते वा इति चेत् बौद्धाः अनुमानं स्वीकुर्वन्ति। कार्यकारणभावाद् वा स्वभावाद् वा नियामकात् अविनाभाव नियमः दर्शनात् न दर्शनात् इति बौद्ध श्लोकः। तत्र बौद्धानां मते
बौद्धानां मते अनुमान प्रमाणं स्वीकृतं कार्यात् कारणानुमानं तैः स्वीकृतं तादात्म्यात् अनुमानं स्वीकृतं तादात्म्य तदुत्पत्तिभ्याम् अविनाभावः इति तेषां वाक्यम् एवञ्च भवद्भिः अनुमानं स्वीक्रियते अनुमितिः स्वीक्रियते परन्तु इयम् अनुमितिः अपरमा इत्युच्यते तत् कथम् अपरमा इति वक्तुं न शक्यते अपि च सामान्यं वस्तु एव सामान्यं वस्तु एव वस्तु नाम सत्य शब्दस्य कालिक संबंधेन यः पदार्थः वर्तते तस्य वस्तु इति नाम वस्तु इति शब्दस्य कालिक संबंधेन वर्तमानम् इत्यर्थः एवञ्च सामान्यादिकं विद्यते एव सामान्यादिकम् अवस्तु इति मतं न युक्तम् इति वयम् अग्रे वक्ष्यामः प्रमेय भागे वक्ष्यामः अतः सविकल्पकं प्रमैव अत्र कश्चन प्रश्नः अन्यैरपि दार्शनिकैः क्रियते अनेनापि क्रियते तत्र सविकल्पकस्य कथं प्रत्यक्षम् इति नाम का अनुपत्तिः प्रत्यक्षम् इति नाम सविकल्पकस्य भवति चेत् भवतः का अनुपत्तिः चेत् इन्द्रियार्थसन्निकर्षेण प्रथमतः निर्विकल्पकं जायते निर्विकल्पकेन अनन्तरं सविकल्पकं जायते निर्विकल्पकेन व्यवधानं भवति चेत् प्रत्यक्षं सविकल्पकं कथं भवति प्रति अक्षम् अक्षणः प्रति प्रत्यक्षम् तत्र अक्षि शब्देन इंद्रियम् उच्यते यथा अक्ष शब्दः इन्द्रियवाचकः तत्र अक्षि शब्दः अपि इन्द्रियवाचकः एवञ्च प्रत्यक्षम् अथवा अक्षम् अक्षं प्रति प्रत्यक्षम् इति भवतु इन्द्रिये सत्येव जायमानं ज्ञानं प्रत्यक्षम् इंद्रियार्थ सन्निकर्ष अनन्तरं जायमानं ज्ञानं प्रत्यक्षम् यदि निर्विकल्पकेन व्यवधानं स्वीक्रियते यदि निर्विकल्पकेन व्यवधानं स्वीक्रियते तर्हि तस्य कथं प्रत्यक्षत्वं भवति का अनुपत्तिः चेत् घटस्य कुलालः कारणं कुलालस्य पिता न कारणम् अन्यथा सिद्धः इत्युच्यते तद्वत् सविकल्पकस्य कारणं निर्विकल्पकस्य कारणम् इन्द्रियं यत्र कारणं भवति तदेव प्रत्यक्षम् इन्द्रियं तु अन्यथा सिद्धं सविकल्पकं प्रति इति प्रष्टुराशयः परंपरया इन्द्रियजन्यत्वात् प्रत्यक्षत्वं यदि स्वीक्रियते तर्हि अनुमितिः अपि परंपरया इन्द्रियजन्या शब्दबोधोपि परंपरया इन्द्रियजन्यः इति चेत् तेषामपि प्रत्यक्षत्वं भवतु मैवं सविकल्पकस्य निर्विकल्पकवदेव साक्षात् अक्षजन्यत्वम् अस्ति सविकल्पकं तत्र मया अक्षि शब्दः चक्षुरिन्द्रियवाचकः अक्ष शब्दः इंद्रिय सामान्यवाचकः अयं भेदः मया नोक्तः तदानीं सविकल्पकम् अपि निर्विकल्पकवत् साक्षात् इंद्रियजन्यं भवति वस्तुतः अन्यत् समाधानम् अस्ति अनन्तरम् अहं वदामि अत्र ग्रन्थे उक्तं समाधानम् इदमेव सविकल्पकं निर्विकल्पकवदेव साक्षात् इंद्रियजन्यम् उक्तं च
ताश्चेन्द्रियानुसारेण जायन्ते पंचकल्पनाः। इंद्रिय अनुसारेण पंचकल्पनाः जायन्ते, पंच सविकल्पकानि जायन्ते। यदि तु आलोच्य सम्मील्य नेत्रे कश्चित् विकल्पयेत्, आलोच्य निर्विकल्पकं प्राप्य, निर्विकल्प आलोचनं नाम निर्विकल्पकम्, आलोचनानन्तरं सम्मील्य अक्षिणी सम्मील्य कश्चन नेत्रे सम्मील्य कश्चन यदि विकल्पयेत्, कश्चित् विकल्पयेत् प्रत्यक्षं नैव मन्यन्ते तल्लौकिक परीक्षकाः। अयम् आशयः यदि निर्विकल्पकानन्तरं नेत्रे निमील्य सविकल्पक ज्ञानं कश्चन प्राप्नोति चेत् तदानीं सविकल्पकं प्रत्यक्षं मास्तु। परन्तु तथा तु नास्ति किल। तत्र ग्रन्थान्तरे उक्तमस्ति विस्फारिताक्षस्य जायमानम् इदं ज्ञानम् इति। एवञ्च सविकल्पकमपि इन्द्रियेणैव जायते इति कृत्वा सविकल्पकं प्रत्यक्षम्। अत्र अन्या युक्तिः आचार्यैः उच्यते सविकल्पकमपि प्रत्यक्षमेव। कुतः इति चेत् इंद्रिय सन्निकर्ष अनुधावनं वर्तते तत्र इति। तदानीं पृष्टम् इंद्रिय सन्निकर्ष अनुधावनम् अस्ति चेत् सविकल्पकं प्रत्यक्षं चेत् कियती सीमा निर्विकल्पकं प्रत्यक्षं, तत्र इंद्रिय सन्निकर्षस्य आवश्यकता अस्ति। तदनन्तरं सविकल्पकं प्रत्यक्षं जायमानं सविकल्पकं प्रत्यक्षं इंद्रिय सन्निकर्ष अनुविधानम् अस्ति। तदनन्तरं जायमानम् अनुमिति रूपं ज्ञानं तदपि इंद्रिय सन्निकर्षम् अनुविधत्ते। कदाचित् प्रत्यक्षं वा इति चेत् तथा नास्ति। अनुमित्यादेः अवश्यम् इंद्रिय सन्निकर्ष अनुविधानम् इति नास्ति। सच निर्बन्धः तत्र नास्ति। सविकल्पके अयं निर्बन्धः अस्ति इति ग्रन्थान्तरे तार्किकैः प्रतिपादितं वर्तते। अपि च परम्परया अक्षजत्वेपि न अनुमानादिषु प्रत्यक्षत्व प्रसंगः। अयं ग्रन्थकारः अन्यया रीत्या अनुमानादिषु अनुमान शब्दः अनिमिति परः ल्युट् प्रत्ययः भावार्थे भवति। मया पूर्वमेव उक्तमस्ति प्राचीन ग्रन्थेषु प्रमाण शब्दः प्रमायापि प्रयुक्तः प्रमाकरणेपि प्रयुक्तः, तथैव अनुमानादि शब्दः शबर भाष्यादिषु तथैव प्रयुज्यमानः दृश्यते। अयं ग्रन्थकारः एवं वारयति अनुमानादिषु अपि परम्परया इन्द्रियजन्यत्वम् अस्ति इति प्रत्यक्षत्वं भवतु इति प्रश्नस्य समाधानम् एवं करोति। योगरूढिः स्वीक्रियते। परम्परया इन्द्रियजन्यत्वेपि सविकल्पकं प्रत्यक्षं, परम्परया इन्द्रियजन्यत्व अविशेषेपि अनुमित्यादेव प्रत्यक्षत्वं नास्ति इति तु योगरूढ्या समाधीयते इति। योगरूढिः भवद्भिः ज्ञाता पंकजम् इति शब्दः। पंके जायते इति पंकजं। पंकजनि कर्तृत्वं कुमुदादिषु अपि वर्तते। अतः योगः रूढिश्च तत्र स्वीक्रियते। रूढ्या अयं शब्दः पंकजनि कर्तृषु मध्ये पद्मे एव भवति इति स्थितिः।
तत्र गुरुमते प्राभाकरमते एवम् उक्तमस्ति पंकजादिषु रूढिः नास्त्येव पंकजादि दृष्टान्तः मास्तु पंकजम् इत्यत्र अवयवशक्तिरेव पंकशब्दस्य पंकः अर्थः ज इत्यत्र ड प्रत्ययः भवति तस्य तावत् पंकजनि कर्तृ तत्र पंकजनि कर्तृत्वं यद्यपि कुमुदादिषु अस्ति तथापि प्रयोगः एव शरणं कुमुदादिषु प्रयोगः नास्ति अत एव कुमुदादिषु पंकजशब्दः न भवति इति तैरुक्तम् अयं सिद्धान्तः भाट्येष्वपि नवीनैः कुत्रचित् उक्तः वर्तते तदयुक्तं पंकजशब्दस्य पंकजशब्दः पद्मे वर्तते नाम पद्मवाचकः इत्यत्र कः हेतुः योगः हेतुः योगो नाम अवयवशक्तिः हेतुः इत्युक्तौ कुमुदादिषु कुतः न प्रयुज्यते इति प्रश्नः अतः रूढिरपि स्वीकर्तव्या अप्रयोगात् अप्रयोगः इति वक्तुं न शक्यते अप्रयोगात् अप्रयोगः इति वक्तुं न शक्यते कुतः इति चेत् अन्योन्याश्रयः भवति कुतः न प्रयोगः इति पृष्टे प्रयोगाभावात् इति वक्तुं न शक्यते एवञ्च तत्र योगरूढिः स्वीकर्तव्या इति एतेषां मतम् इदञ्च सविकल्पकं पंचधा विभक्तमिति मया पूर्वमेव उक्तमस्ति दण्डी अयं द्रव्यविकल्पः चैत्रः अयम् इति तु नामविकल्पः श्यामः अयम् इति गुणविकल्पः गायति अयम् इति क्रियाविकल्पः अनन्तरं जातिविकल्पः अयं गौः इति जातिविकल्पः इति उक्तमस्ति तत्र मूलग्रन्थे श्लोकवार्तिके शास्त्रदीपिकायां च अयं प्रश्नः कृतः तत्र प्रत्यभिज्ञा इति षष्ठः विकल्पः इति तत्र नामविकल्पनायाम् अन्तर्भावः एतैः क्रियते इति उक्तमस्ति तत्र नाम प्रत्यभिज्ञा सोऽयम् इति प्रत्यभिज्ञायाः आकारः तत्र संस्कार सहित इंद्रियेण एकं ज्ञानं जायते चेत् तस्य ज्ञानस्य प्रत्यभिज्ञा इति नाम प्रत्यभिज्ञा इति नाम तत्र स एवायम् इति प्रत्यभिज्ञायाः आकारः सोऽयम् इति आकारोपि प्रदर्श्यते तत्र यत्र तावत् शब्दवाच्यत्वं विकल्प्यते गोविंदोयं चैत्रोयम् इति तत्र नामकल्पना इत्युच्यते नामकल्पना इत्युच्यते पूर्वं नाम्ना कश्चन पदार्थः ज्ञातः सः इदानीं नामविशिष्टतया स्मारितः भवति चेत् गोविंदोयं चैत्रोयम् इति नामविकल्पना भवति तद्वदेव प्रत्यभिज्ञापि भवति प्रत्यभिज्ञास्थले सोऽयम् इति आकारः उच्यते तत्र तत्ता इति अंशः पूर्वं ज्ञाता स्मर्यते पूर्वं ज्ञाता तत्ता तत्काल तद्देश विशिष्टता
इदानीं संस्कार बलेन आनीयते इति कृत्वा नाम विकल्पनायां प्रत्यभिज्ञायाः अंतर्भावः भवति इति तत्र वार्तिककाराणाम् अभिप्रायः। तत्र शब्दार्थ संबंधं प्रमातुः स्मरतोपि या बुद्धिः पूर्वगृहीतार्थ संधानात् उपजायते इति वार्तिकम्। तत्र शब्दार्थ संबंधं प्रमातुः स्मरतोपि या बुद्धिः पूर्वगृहीतार्थ संधानात् उपजायते इति। शास्त्र दीपिकायां तो नाम विकल्पनायां अंतर्भावः पार्थसारथि मिश्रेण सम्यक् प्रतिपादितः वर्तते इति स्थितम्। एवं सामान्यतः अस्माभिः निर्विकल्पक सविकल्पक विषये उक्तमस्ति। नैयायिकमते अपि नैयायिकमते सविकल्पकं निर्विकल्पकं च कीदृशमिति किञ्चित् मया पूर्वम् उक्तं। तत्र मतभेदः वर्तते इत्यपि मया उक्तं। सः अंशः इदानीं मया नोच्यते। भाट्टमतस्य प्रस्तावः एव अत्र कर्तव्यः इति कृत्वा श्वः तर्कस्वरूप विषये वदामि। तर्कः इति वर्तते सूक्ष्मः विषयः, अवश्यं ज्ञातव्यः विषयः। तर्को नाम कः, तस्य प्रभेदाः के इति विषये वदामि।